इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। ज्ञानोदय तीर्थ क्षेत्र की जो बात की तो कई बच्चों ने सबने, ज्ञानोदय तीर्थ क्षेत्र तो वैसे ही अंतरराष्ट्रीय क्षेत्र स्वतः ही है। और जब से मुनि सुब्रतनाथ भगवान आए हैं, पहला संसार का तीर्थ क्षेत्र है जो प्रतिष्ठा के पहले ही महा अतिशयकारी बन गया। जय हो। प्रतिष्ठा के पहले हर क्षेत्र प्रतिष्ठा होती है, प्रतिष्ठा के बाद फिर वर्षों निकलते हैं, फिर अतिशय बनता है। ज्ञानोदय की अभी प्रतिष्ठा हुई नहीं है और संसार का सबसे बड़ा अतिशयकारी तीर्थ क्षेत्र इस समय ज्ञानोदय तीर्थ है। संसार का कह रहा हूं अतिशय में, क्योंकि सबसे बड़ी ऊर्जा और शक्तिमान भूगर्भ से प्राप्त मुनि सुब्रतनाथ भगवान ज्ञानोदय तीर्थ क्षेत्र नारेली में विराजमान। आज संसार की जितनी भी मूर्तियां हैं, सभी मूर्तियों से शक्तिमान, ऊर्जावान, अतिशयकारी मूर्ति इस समय ज्ञानोदय तीर्थ क्षेत्र में विराजमान है। और जब संसार की सबसे बड़ी अतिशयकारी एनर्जी वाली मूर्ति है और उस मूर्ति की तुम सेवा करते हो, तो इसे यानी इतना कि संसार की सारी मूर्तियों की सेवा करना और ज्ञानोदय की एक मुनि सुब्रतनाथ की सेवा करना बराबर है। जय हो। संसार में जितनी मूर्तियां हैं सबकी सेवा एक तरफ निकाल लीजिए और ज्ञानोदय की अकेली मूर्ति की सेवा, सारी मूर्तियों पर अभिषेक करना संसार में और ज्ञानोदय तीर्थ क्षेत्र की मूर्ति का अभिषेक, सारे तीर्थ क्षेत्रों की शांति धारा करना और ज्ञानोदय तीर्थ क्षेत्र के मुनि सुब्रतनाथ भगवान की शांति धारा करना, ये कितना बड़ा महान अतिशय। यानी सबसे ज्यादा ताकत एनर्जी उसके पास है। सारे तीर्थों की मूर्ति की शांति धारा कर ली, सारे तीर्थों, और एक शांति धारा मुनि सुब्रतनाथ ज्ञानोदय तीर्थ क्षेत्र नारेली अजमेर की तो वो उसकी बराबर की ताकत रखती है, बल्कि उससे भी कई गुनी ताकत रखती है। ॐ ह्रीं श्रीं क्लीं ऐव अर्हं वं मम हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तल्यनुचिति स्वाहा तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्मात्ताञ्जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। सकल भुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविष्माप्तं स्नातकं स्नाप्य यद्विश्वारामिला प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं सुगंधित बप्पू विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं श्वेतरहित विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं मलमूत्रहित विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं हितमित वचन सहित विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं अतुल बल विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं श्वेतरक्त विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं अष्टाधिक सहत लक्षण विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं समचतुर संस्थान विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं वज्रषम नारसहनन विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं स्वीक्षिता विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं आकाश गमन विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं चतुर्मुख विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं दया दृष्टि विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं उपसर्ग रहित विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं कबलाहार रहित विशेषण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलनिस्वामते स्वाहा। ॐ ह्रीं। संपूर्ण कला विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम नक्केश वृद्धि रहित विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम अपलक दृष्टि विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम छाया रहित विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम सर्वभाषा विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम मैत्री भाव विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम दिशा निर्मलता विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम निर्मल आकाश विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम सर्व ऋतु फलित विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम निर्मल भूमि विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम स्वर्ण कमल विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम सुगंधित पवन विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम जयध्वनि विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम गंधोदक वृष्टि विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम कंटक भूरहित विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम पंच आश्चर्य विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम शोक वृक्ष विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम छत्रत्रय विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम दुंदुभि विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम सभिन्न श्रोतत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर स्वादित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर घ्राणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम दूर श्रवणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम दस पूर्वित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम चतुर्दश पूर्वित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्रज्ञा श्रवण बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्रत्येक बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम बाधित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं महातपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं घोर तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति ओम स्वाहा। ह्रीं घोर पराक्रम तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति ओम स्वाहा। ह्रीं अरम मन वचन काय तिरुक मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं आमर्ष औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम छैल औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम जल औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम मल्ल औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति ओम स्वाहा। ह्रीं अरम विप्रस औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम मुख निर्विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम दृष्टि निर्विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम दृष्टि विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम क्षीर स्राविशुद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम मधुस्राविशुद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अमृत स्राविशुद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम सर्पी स्राविशुद्युक्त श्री मनुष्यनाथ जनेन्द्राय जनन नमः। शुभंति स्वाहा। ओम ह्रीं अरम अक्षीर महानसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं अरम अक्षीण महालय रिद्धि युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। जनन शुभंति स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अरहं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच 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 पच। ओम नमो अरहम झम झीं छीं हम शाह झम भम ह्रा या शाह छाम छीं छूं छे छै छोम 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 छम छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं भ्रा द्रां द्रीं द्रावय ठाट। भारतवर्ष में जितने आचार्य मुनि are का छुल्लक छुल्लिका संघ है, समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यार्थं सर्वार्थं श्रीमद्भगवत अरस सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान महेंद्र कुमार जी, श्रीमती मंजू जी, हेमेंद्र जी, श्रीमती अनीता जी, अमित जी, श्रीमती रीमा जी, अक्षत जी, खुशी जी, सौर्या जी, प्रियांशी जी, समस्त टोंगिया परिवार चित्तौड़गढ़ निवासना पूरे परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। श्रेष्ठ अंशुल जैन दिल्ली निवासना पूरे परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ नैमी चंद जी जैन, श्रीमती रेखा जैन, स्वाति जैन मांगलिक कार्य हेतु मंगलमय शुभकामना। शशांक जैन स्वाति के मांगलिक कार्य हेतु बहुत बहुत मंगलमय शुभकामना। विदिशा निवासना श्रेष्ठ स्वराज जैन, श्रीमती शशि जैन, नवीन जैन, श्रीमती स्वाति जैन, रियान जैन, दिवान जैन गजियाबाद निवासना पूरे परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमान बीरसेन जी, अनीता जी, विवेक जी, शिवानी जी, विनय जी, प्रियंका जी, सौरभ जी, स्टेन जी, आदि जी, वर्धमान, ऋषभ, विनोनिका जैन दिल्ली परिवार के लिए मंगलमय शुभकामना। श्री रवि जी, अमित जी, राखी जी, पूर्ण जी, अवनी जी, नुपुर जी, मनोज जी, रितु जी, नवीन जी, युक्ता जी, राहुल जी, नेमचंद जी, अनीता जी, नमन जी, परेश, श्वेता जी, अनन्या जी, किनारे दिल्ली परशु, अशोक कुमार जी, राजन जी, कामनी जी, प्रदीप जी, राजकुमार जी, सपना जी, सिद्धार्थ जी, नमिता जी, सिद्धांत जी, सुरभि जी, समस्त कासरीवाल पर अजमेर के लिए श्रेष्ठीमती राजदेवी जी, बसंत जी, श्रीमती पिंकी जी, नवीन जी, सारिका जी, आशीष जी, रिंकू जी, हर्षिल जी, रिया जी, खुशी जी, परब जी, पुलकित जी, अरहम जी, आर्यन जी, जयपुर परिवार शुभकामना। रेमीचंद जी, रेखा जी, सत्संग स्वाति जी, विदिशा परिवार शुभकामना। श्रेष्ठ मुकेश जैन, संकित जैन, ऋषभ जैन, साक्षी जैन, वैभव जैन, अंशुल जैन, आकांक्षा जैन, अनिरुद्ध जैन समस्त परिवार दिल्ली के शुभ श्रेष्ठ जीवन पारस कुमार जी, इंदरमल जी, इंदिरा देवी जी, महेंद्र कुमार जी, रिंकू जी, सुरेंद्र जी, शिल्पी जी, नरेंद्र जी, अंकिता जी, जना अखिलेश जी, तन्मय जी, निविद जी, निहित जी, समस्त परिवार जिराना जिला टोंक के लिए मंगल। श्रेष्ठ श्रीमती पूनम जैन, श्रीमान ईशान जैन, श्रीमती सोनिका जैन, आरणा जैन, दिनेश जैन, दीपिका जैन, जतिन जैन, गाजियाबाद परिवार के लिए मंगल शाम। श्रेष्ठी अभीष कुमार जैन, श्रीमती बीना जैन, राहुल जैन, रुचि जैन, अक्षत जैन, दिया जैन, समस्त परिवार पूना निवासना। श्रेष्ठ उत्तम चंद जैन, शशिभाई जी, ब्रह्मचारिणी दर्शिता दीदी जी जैन, दीपक जैन, रोशनी जैन, देव जैन, वेद जैन, यश जैन, सागर निवासना अकलंक शरणालय परिवार के बहुत बहुत शुभकामना। विमल जी, वंदना जी, विपिन जी, श्वेता जी, अरहन जी, बिनी जी, विवेक जी, गुंजा जी जैन, पेंड्राडोड निवासना छत्तीसगढ़ पूरे परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्री शांति भट्टारक पाद प्रशांत सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परस्वर्ग प्रसन्तुनः। ओम वृषवाद श्री वर्धमान पर्यंत चतुर्विंशति अरंतो भगवंत सर्वज्ञ परमंगल नाम दिया समस्त शांतिहारा परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म का च सिद्धिं प्रच्छन्तुनः। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्न कृपाय दिव्य तेजमूर्तय प्रभा मंडल मंडिताय द्वादश गण सताय अनंत चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्य सुभिताय अष्टादशोश्रिताय षट्चत्वारि गुण सहिताय परमेष्टि परम परिताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोक मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन विसुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मण भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविक श्रेष्ठ महेंद्र कुमार जैन, श्रीमती मंजू जी, हेमेंद्र जी, अनीता जी, अमित जी, रीमा जी, अक्षत जी, खुशी जी, सौर्या जी, प्रियांशी जी, समस्त टोंगिया परिवार चित्तौड़गढ़ के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ नेमी चंद जी, श्रीमती रेखा जी, स्वाति के मांगलिक कार्य तुम बहुत बहुत मंगलमय शुभकामना। शशांक जैन विदिशा निवासना, अंशुल जैन दिल्ली निवासना परिवार के लिए शुभकामना। श्रेष्ठ अशोक कुमार जी, राजन जी, कामनी जी, प्रदीप जी, राजकुमार जी, सपना जी, सिद्धार्थ जी, नमिता जी, सिद्धांत जी, सुरभि जी, काशलीवार अजमेर निवासना, रवि जी, अमित जी, राखी जी, पुण्य जी, अभिनी जी, नुपुर जी, मनोज जी, रितु जी, नवीन जी, युक्ता जी, राहुल जी, नेमचंद जी, अनीता जी, नमन जी, परेश, श्वेता जी, अनन्या जी दिल्ली परिवार शुभकामना। श्रेष्ठ वीरसेन जी आरोग्यार्थम स्वास्थ्यावर्तम अनीता जी जैन स्वास्थ्य की बहुत बहुत मंगल। विवेक जी, शिवानी जी, विनय जी, प्रियंका जी, सौरभ जी, अश्विन जी, आदि जी, वर्धमान जी, ऋषभ जी, विरोनिका जी दिल्ली परिवार शुभकामना। श्री राजा देवी जी, वसंत जी, श्रीमती पिंकी जी, नवीन जी, सारिका जी, आशीष जी, रिंकू जी, हर्षल जी, रिया जी, खुशी जी, पर्व जी, पुलकित जी, आरएम जी, आरएम जी, समस्त परिवार जयपुर श्रेष्ठ श्रीमान मुकेश जैन, सुरेंद्रपाल जैन, संगीता जैन, ऋषभ जैन, साक्षी जैन, वैभव जैन, सोनल जैन, अंशुल जैन, आकांक्षा जैन, अनिरुद्ध जैन दिल्ली परिवार शुभकामना। श्रेष्ठ में पारस कुमार जी, इंद्रमल जी, इंदिरा देवी जी, महेंद्र जी, रिंकू जी, सुरेंद्र जी, शिल्पी जी, नरेंद्र जी, अंकिता जी, श्रेष्ठी अखिलेश जी, तन्मय जी, निविद जी, निहित जी, समस्त परिवार जिराना डिला टोक के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमान पूनम जैन, ईशान जैन, श्रीमती शौनिका जैन, अरुणा जैन, दिनेश जैन, श्रीमती दीपिका जैन, जतिन जैन, समस्त परिवार गाजियाबाद निवासना। श्रेष्ठ अभिष कुमार जैन, बीना जैन, राहुल जैन, रुचि जैन, अक्षय जैन, दिया जैन, पूना निवासना परिवार श्रेष्ठ उत्तम चंद जी, ब्रह्मचारिणी हर्षा दीदी मंगल श्रीमती शशिभाई जैन, दीपक जी, रोशनी जी, देव जी, वेद जी, एस जी, सागर पर अकलंक सरनाल परिवार शुभकामना। विमल जी, वंदना जी, विपिन जी, श्वेता जी, अरहम जी, विनीत जी, विवेक जी, गुंजा जी, पेंडा रोड परिवार के लिए बहुत बहुत मंगलमय शुभकामना। समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता, समस्त मंदिरकर्ता, समस्त गोसाणता, समस्त दातारों के लिए बहुत बहुत मंगल। जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके शुभ, किसी परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगलमय शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो। श्री जन अभिषेक अस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दोष कन्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथाय शांति कराय, सर्व विघ्न विनाशनाय, सर्वगपत्य विनाशनाय, सर्पर्क छत्रभद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम ह्रां ह्रीं ह्रूं ह्रां ह्रां से अवसनम मम सर्व विघ्न शांतिम कुरु कुरु मस तुष्टिम कुरु कुरु मस पुष्टिम कुरु कुरु स्वाहा। मम कामं रति कामं वली कामं क्रोधं पापं वैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं राजभयं सर्वदुष्टभयं सर्वसिंहादिभयं ग्रहभयं सर्वदोषव्याधिं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कर्णरोगं फंगस रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च धर्मारे सर्वजस्सु गो महिष्मारे सर्वासिधान वचतो गलपत्र पुष्प फलमारे सर्वाष्टमारे सर्वगुरुर्वैताल साक्नि डाक्नि भयानि सर्वेदनीयं सर्वमोहनीयं सर्वास्तमारे अस्माकं श्रावक श्रेष्ठ श्रीमान महेंद्र कुमार जी, श्रीमती मंजू जी, हेमेंद्र जी, श्रीमती अनीता जी, अमित जी, श्रीमती रीमा जी, अक्षय जी, खुशी जी, सौर्या जी, प्रियांशी जी, समस्त टोंगिया परिवार चित्तौड़गढ़ निवासना पूरे परिवार की सुख शांति समृद्धि आरोग्यता की मंगल अंशुल जैन दिल्ली परिवार शुभकामना श्रेष्ठी नैमीचंद जी, श्रीमती रेखा जी, स्वाति जी, मांगलिक कार्य हेतु बहुत बहुत मंगलमय शुभकामना। शशांक जैन, विदिशा परिवार श्री स्वराज जी जैन, श्रीमती शशि जैन, नवीन जैन, श्रीमती स्वाति जैन, रेयान जैन, दिव्यांग जैन, गाजियाबाद परिवार के लिए मंगलमय शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञान की शांति देखते हैं उस समस्त परिवार के लिए मंगलमय शुभकामना। अशुभ करजन दुखानी, अशुभ करजन दुखानी, अशुभ करजन दुखानी, दुष्ट धन कृतान मंत्र तंत्र दृष्टि मिष्टि छल छद्र दोषान सर्व दुष्ट देव दाना भी नन्हा सिंह निकर दोषान सरष्टकुली नाग जनित विषयानि स्थावर जंगम वृश्चिक सर्पादि कर दोषान श्रेयस्पति के दोषान शत्रुमाटन विद्वेषन मोहन वशीकरण दोषान ओम ह्रीं असभ्य श्री दिगंबर जैन ज्ञानोदिति छित नारी रस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्माण काल सन्नन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर्य शांति पूरा पूरा सर्जीवानंद सृजनानंद प्रभव्यानंद गोकुलानंद राजानंद ग्राम नगर कीट करवट मट्टा पत्तानंद संभानंद सर्वानंदनम कुरु स्वाहा। यस् सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्यम क्षयरोगं सहस्रस्तु विधेयते श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं श्रावक श्री श्रीमान महेंद्र कुमार जैन, श्रीमती मंजू जी, हेमेंद्र जी, अनीता जी, अमित जी, रीमा जी, अक्षय जी, खुशी जी, सौर्य जी, प्रियांशी जी, समस्त टोंगिया परिवार चित्तौड़गढ़ के श्रीमान श्रीमती पूनम जी, श्रीमान ईशान जी, श्रीमती सोनिका जी, अरुणा जी, दिनेश जी, श्रीमती दीपिका जी, जतिन जी, गाजियाबाद परिवार शुभकामना श्रेष्ठ अभिष कुमार जी, बीना जी, राहुल जी, रुचि जी, अक्षय जी, दिया जी, पुनः परिवार शुभकामना श्रेष्ठ उत्तम चंद जी, श्रीमती शशिबाई जी, ब्रह्मचारी दर्शिता दीदी जी, दीपक जी, रोशनी जी, देव जी, वेद जी, यशा जी, सागर अकलन परिवार के लिए बहुत बहुत अकलन शरणाय परिवार के लिए शुभकामना। विमल जी, वंदना जी, विपिन जी, श्वेता जी, अरहम जी, विनीत जी, विवेक जी, गुंजा जी जैन, पेंटा रोड छत्तीसगढ़ के लिए भी बहुत बहुत मंगलमय शुभकामना। तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुल गोत्र धन्नानि सदा सन्तु, सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं ऐं हरमस्य औसना विद्येन वृतानां रम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासम सकल सुख फलिदल्पम धीरम वीरम सर्वचित कीर्तिम सिद्धिं वृद्धिं समृद्धि प्रतिदत्तचै प्रतापम कांतिं शांति समाधि वृतता जगमाम उत्तमाम शांतिदारा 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 संपूज गानां प्रतिपालकन समान तपोधनानम देशस्य राष्ट्र पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।